वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः नमः। शुद्धिकौमुदी वर्गे एतदस्ति 22तमं सत्रम्। पूर्वतने सत्रे वयं पन्थाह्वानशब्दविषये चिन्तनं कुर्वन्तः आस्म। पन्थाह्वानम् इति प्रयोगः असमीचीनः, स्पर्धाह्वानम् इति वक्तव्यम् इति निर्णयः श्रावितः आसीत्। अनन्तरं प्रसङ्गवशात् तत्र यः पथिशब्दः अस्ति, पथिन्निति नकारान्तः शब्दः इति चिन्तनं कृतम् आसीत्। तस्मात् कारणात् पथसञ्चलनम् इति प्रयोगः अपि न तथा शुद्धः इति उक्तम् आसीत्। पथिसञ्चलनम् इति वक्तव्यम् इत्यपि उक्तम् आसीत्। किन्तु पश्चात् परिशीलनेन केषुचित् कोशेषु पथः इति अकारान्तशब्दः अपि अस्ति। तस्मात् कारणात् पथसञ्चलनम् इति शब्दः अपि भवितुमर्हति। अकारान्तः पथशब्दः अपि अस्ति। वातः पथश्च मार्गश्च इति त्रिकाण्डकोशे एवम् उक्तमपि अस्ति। तस्मात् कारणात् पथः इति अकारान्तशब्दः अस्ति इति स्वीकुर्मः चेत् पथसञ्चलनम् इति प्रयोगस्तु भवितुमर्हति। किन्तु पन्थः इति शब्दस्तु नास्त्येव। पन्थः आह्वानं, पन्थाह्वानं स शब्दः अपि भवितुं नार्हति। तथैव अपेक्षितः अर्थः अपि न सिद्ध्यति। तस्मिन् अर्थे यदि इष्यते स्पर्धाह्वानम् इति शब्दस्य एव प्रयोगः करणीयः। अद्यतनं वाक्यं परिशीलयामः। अनन्तरम् अग्रिमं वाक्यमस्ति शुद्धिकौमुदी पुस्तके 82तमे पृष्ठे द्वितीयं वाक्यम् एतदस्ति। कार्यकर्तारः एव एतस्य कार्यस्य आशाज्योतिषः सन्ति। आशाज्योतिषः सन्ति। के सन्ति? कार्यकर्तारः सन्ति। कार्यकर्तारः पुरुषाः। एते कार्यकर्तारः आशाज्योतिषः सन्ति। तथा वाक्यप्रयोगः कृतः अस्ति। आशाज्योतिषः इति अस्थाने आशाज्योतिंषि इति प्रयोक्तव्यम्। ज्योतिः, ज्योतिषी, ज्योतिंषि, आशाज्योतिंषि इति प्रयोगः करणीयः। शब्दान्तरं वा। ज्योतिष्शब्दः सकारान्तः, नपुंसकलिङ्गः च। आशायाः ज्योतिंषि, आशाज्योतिंषि। षष्ठी तत्पुरुषसमासः अयम्। तत्पुरुषे उत्तरपदस्य प्राधान्यं भवति। उत्तरपदस्य यत् लिङ्गं तदेव लिङ्गं समस्तपदस्यापि। कार्यकर्तारः सन्तु नाम ते आशायाः ज्योतिंषि। ज्योतिष्शब्दः नपुंसकलिङ्गः, तस्य लिङ्गं तु नपुंसकं लिङ्गम् अस्ति। तस्मात् कारणात् आशाज्योतिंषि इति वक्तव्यम्। अतः आशाज्योतिंषि इति रूपम्। आशा ज्योतिः येषां ते
इति यदि विग्रहः क्रियते बहुव्रीहि समासं कृत्वा आशा ज्योतिः येषां ते इति विग्रहे कृते सति आशा ज्योतिषः इति रूपं भवितुमर्हति, किन्तु सः अर्थः अत्र न अभिप्रेतः। अत्र यः अर्थः अभिप्रेतः अस्ति तम् अर्थम् अवगमयितुम् आशाज्योतींषि इति शब्दस्य एव प्रयोगः करणीयः। अग्रिमं वाक्यमस्ति, ऐषमे वर्षे महाकार्यक्रमः करिष्यते अस्माभिः। गते वर्षे महाकार्यक्रमः न कृतः, ततोपि पूर्वतने वर्षे महाकार्यक्रमः न कृतः, ऐषमे वर्षे करिष्यते इति वाक्यप्रयोगः श्रूयते। ऐषमे वर्षे इति असाधुः प्रयोगः। तर्हि साधुः प्रयोगः कः? किं वक्तव्यम् इति चेत् ऐषमः वर्षे, ऐषमः वर्षे इति प्रयोक्तव्यम्। किमर्थम् इति चेत् वर्तमानं वर्षं तदेव उच्यते ऐषमः इति, वर्तमानं वर्षम् इत्येव। तत्र इदमः इष् समसण् प्रत्ययश्च संवत्सरे इति वार्तिकम् अस्ति। तेन वार्तिकेन सद्यः परुत्परायैषम इत्यादि सूत्रस्य अनन्तरं समसण् प्रत्ययः इदं शब्दात्, इदं शब्दः अस्ति, तस्मात् समसण् प्रत्ययः भवति। समसण् प्रत्ययान्तं रूपं यद् भवति तत् अव्ययं भवति। अतः तस्य सप्तम्यादिषु रूपभेदः न भवति, अव्ययं। सर्वासु विभक्तिषु तस्य समानं रूपं भवति। प्रथमाविभक्तौ अपि ऐषमः इत्येव, द्वितीयविभक्तेः अर्थेपि सप्तमविभक्तेः अर्थेपि ऐषमः इत्येव रूपं भवति। ऐषमः इति शब्दः विसर्गयुक्तः सन् अकारान्तभ्रमं जनयति। ऐषमे वर्षे इति कश्चन वाक्यप्रयोगं कृतवान् खलु, तस्य भ्रमः कथं सञ्जातः इति चेत् ऐषमे वर्षे, ऐषमः इत्यस्ति, ऐषमः इति प्रथमविभक्तिः, रामः कृष्णः इतिवत्, वर्षे इति तु सप्तमीविभक्तिः अस्ति, अस्यापि सप्तमीविभक्तिः करणीया इति कृत्वा ऐषमे वर्षे इति कश्चन प्रयोगं कृतवान्। किन्तु ऐषमः शब्दः विसर्गयुक्तः सन् अकारान्तभ्रमं जनयति। तस्मात् ऐषमे वर्षे इति प्रयोगः क्रियते क्वचित्। तस्य तु अव्ययत्वात् तादृशः प्रयोगः दुष्यति, तथा प्रयोगः न करणीयः। अन्योपि कश्चन विषयः अत्र स्मर्तव्यः अस्ति। ऐषमः इत्यत्र मूर्धन्यषकारः, तालव्यषकारः नास्ति, मूर्धन्यषकारः अस्ति। ऐषमः इत्यत्र मूर्धन्यषकारः न तु तालव्यः षकारः इत्यपि स्मर्तव्यम्। अतः ऐषमः इति तालव्यषकारसहितं रूपं नास्ति, ऐषमः इति मूर्धन्यषकारसहितं रूपमेव प्रयोक्तव्यम्। इतः परं शुद्धिकौमुदी पुस्तके 83तमं पृष्ठं, तत्र प्रथमं वाक्यम् इदम् अस्ति। परेद्युः तेन
नगरं प्रति गतम्। कश्चन प्रवासार्थं गतवान् आसीत्। रात्रौ सः ग्रामे शयनं कृतवान्। परेद्युः तेन नगरं प्रति गतम् इति वाक्यप्रयोगः क्रियते। परेद्युः इति अप्रशस्तम्, अशुद्धम् इति न वदति ग्रन्थकारः। सः वदति परेद्युः इति अप्रशस्तम्। तर्हि किं प्रयोक्तव्यं? परेद्यवि इति प्रयोक्तव्यम्। किमर्थम् इति चेत् परस्मिन् अहनि अन्यस्मिन् दिने इत्यर्थे। परस्मिन् अहनि इत्यर्थे परस्मात् येद्यव्यहनि इति वार्तिकेन परशब्दात् येद्यवि प्रत्यये परेद्यवि इति रूपम्। परशब्दः अस्ति, तस्मात् येद्यवि प्रत्ययः भवति, तदा परेद्यवि इति रूपं सिद्धं भवति। एवं सिद्धं यत् रूपमस्ति एतदस्ति अव्ययम्। तर्हि किमर्थं परेद्यवि इति उच्यते इति चेत् अन्येद्युः, पूर्वेद्युः, उभयेद्युः इत्यादयः प्रयोगाः यथा सन्ति तथैव इति मत्वा परेद्युः इति प्रयोगः क्रियते। किन्तु अन्येद्युः, पूर्वेद्युः, उभयेद्युः इत्यादिषु येद्युस् प्रत्ययः, येद्युस् प्रत्ययः दृश्यते इति कृत्वा परेद्युः इत्यत्रापि तथैव येद्युस् प्रत्ययः इति केचन भावयन्ति। अतः एतदपि तथैव रूपं भवति, परेद्युः इति रूपं भवति इति चिन्तयन्ति। किन्तु परशब्दात् येद्युस् प्रत्ययः न विहितः, अपितु येद्यवि प्रत्ययः विहितः अस्ति। विशेषतया येद्युस् न भवति, येद्यवि प्रत्ययः इति विशेषतया विहितः अस्ति। तस्मात् परेद्यवि इति रूपं सिद्धं भवति। अमुकः, पुरतः इत्यादिवत् परेद्युः इति अव्युत्पन्नः पृषोदरादिः वा साधुः इति वदन्ति केचन। व्याकरणे पृषोदरादिगणः इति कश्चन गणः अस्ति। तत्र बहवः अव्युत्पन्नाः शब्दाः स्थापिताः सन्ति। एषोऽपि तादृशः एव कश्चन शब्दः। अतः पृषोदरादिगणे अस्ति, भवितुमर्हति इति कारणतः परेद्युः इत्यपि साधुः इति केचन वदन्ति। परेद्युः इति मुग्धबोधव्याकरणात् साधु इति वदति शब्दकल्पद्रुमः। शब्दकल्पद्रुमः महान् कोशः अस्ति, प्रामाणिकः कोशः अस्ति। अतः तत्र स्पष्टतया लिखन्ति मुग्धबोधव्याकरणम् इति किञ्चन व्याकरणमस्ति। तन्मतानुसारेण परेद्युः इति शब्दः अपि साधुः इति। तस्मात् कारणात् परेद्युः इत्यपि प्रयोक्तुं शक्यते, किन्तु परेद्यवि इति कथनमेव प्रशस्ततरम्। अतः वयं तु विशेषतया परेद्यवि इत्येव कथयामः। कदाचित् कश्चन परेद्युः इति वदति चेत् दोषः एव इति अस्माभिः आग्रहः न करणीयः। परेद्युः इत्यपि साधुः इति मुग्धबोधव्याकरणानुसारेण साधयितुं शक्यमिति शब्दकल्पद्रुमे दर्शितमस्ति इति वक्तुं शक्नुमः।
ततः अग्रे वाणिज्ये महत् नष्टं प्राप्य सः खिन्नः। कश्चन वाणिज्यं कर्तुम् इष्टवान्, बहु मूलधनं सः तत्र विनियुक्तवान् अस्ति, किन्तु किं जातम् इति चेत् वाणिज्ये महत् नष्टं प्राप्तवान्। महत् नष्टं प्राप्य सः खिन्नः इति वाक्यप्रयोगः अस्ति। अत्र नष्टम् इति शब्दः अस्थाने। सः वाणिज्ये नष्टं प्राप्तवान् इति न वक्तव्यं, हानिं प्राप्तवान् इति हानिशब्दः प्रयोक्तव्यः। लाभः इत्यस्ति, तस्य विरुद्धशब्दरूपेण नष्टम् इति। लाभः नष्टम् इति अस्माकं भाषासु वयं वदेम, किन्तु संस्कृते तथा न भवति। लाभः इत्यस्य विरुद्धशब्दः भवति हानिः। अग्रे वदति ग्रन्थकारः, किमर्थं नष्टम् इति न वक्तव्यम् इति चेत् नष्टं नाम अदृश्यतां गतं। नष्ट अदर्शने इति धातुः अस्ति, तस्मात् कारणात् नष्टं नाम अदृश्यतां गतम्। अदर्शनं यद् गतम् अस्ति तादृशं नष्टम्। प्रकृतवाक्ये अदृश्यतां गतस्य कस्यचित् पदार्थविशेषस्य प्रस्तावः न स्वीक्रियते। वाणिज्ये महत् नष्टं प्राप्य अस्मिन् वाक्ये अदृश्यतां गतस्य कस्यचित् विषयः न चिन्त्यते। लाभस्य विरुद्धं पदम् इष्यते अत्र, तच्च हानिः इति पदम्। यथा आरम्भे एव मया उक्तं, लाभः इत्यस्य विरुद्धः शब्दः भवति हानिः। तस्मात् हानिशब्दस्य प्रयोगः एव उचितः। अतः सः वाणिज्ये महतीं हानिं प्राप्य खिन्नः जातः। एवं वाक्यप्रयोगः करणीयः। अग्रिमं वाक्यमस्ति, जातिपन्थभेदाः न भवेयुः समाजे। अस्माकं समाजे बहुविधाः भेदाः दृश्यन्ते। जातिकारणकः भेदः अस्ति, पन्थकारणकः भेदः अस्ति, राज्यकारणकः भेदः अस्ति इत्यादीनि वाक्यानि श्रूयन्ते। किन्तु अत्र अस्मिन् अर्थे पन्थशब्दस्य प्रयोगः न करणीयः। पन्थः इति तु अपशब्दः एव, पूर्वमपि उक्तमस्ति, पन्थाह्वानं न भवति इत्यत्र। पन्थः इति अपशब्दः। तर्हि जातिपन्थभेदाः इत्यत्र किं वक्तव्यम् इति चेत् उपासनापद्धतिः इति पदान्तरं वा प्रयोक्तव्यम्। अस्माकं समाजे अनेकाः जातयः सन्ति, अनेके पन्थाः सन्ति इति वदन्ति। तथा न वक्तव्यं। तस्मिन् अर्थे अनेकाः उपासनापद्धतयः सन्ति इति प्रयोगः करणीयः। शक्यं चेत् तादृशं शब्दान्तरम् अन्विष्यताम्। तावत्पर्यन्तं तु वयम् उपासनापद्धतिः इति वक्तुं शक्नुमः एव। समाजे उपासनापद्धतयः सन्ति बहवः। तत्कारणतः वैषम्यम् अपि दृश्यते। तद् वैषम्यं न भवेत् समाजे इति वक्त्रा इष्यते वक्तुम्। एतद् वाक्यं यः वदन्नस्ति वक्ता, जातिपन्थभेदाः न भवेयुः समाजे इति यः वदन्नस्ति, तस्य एषः आशयः।
प्रादेशिकभाषासु पान्थपन्थादयः शब्दाः उपयुज्यन्ते तदर्थम्। संस्कृते तु तादृशं पदं नास्ति तस्मिन् अर्थे। पान्थशब्दः अस्ति संस्कृतेपि, अतः उपासनापद्धतिः इति पदान्तरं वा प्रयोक्तव्यम्। अग्रिमं वाक्यमस्ति, स च कश्चन प्रामाणिकः पुरुषः। कश्चन पुरुषः अस्ति अस्माकं परिचितः, सर्वकारीयः उद्योगी अस्ति इति चिन्तयामः। सः कदापि अन्यस्मात् उत्कोचं न गृह्णाति, असत्यं न वदति, एवम् अत्यन्तं योग्यः कश्चन पुरुषः अस्ति। तस्य विषये वाक्यप्रयोगः क्रियते, स च कश्चन प्रामाणिकः पुरुषः इति। मातृभाषायाम् एवं प्रयोगः क्रियते। प्रामाणिकः इति प्रयोगः अस्थाने। प्रामाणिकशब्दः अस्ति संस्कृते, सः पुरुषः प्रामाणिकः इति एषः प्रयोगः अस्थाने। तर्हि किं वक्तव्यम् इति चेत्, सः पुरुषः ऋजुः अथवा निष्कपटः इत्यादयः शब्दाः प्रयोक्तव्याः। पदान्तरं वा प्रयोक्तव्यम्, अन्यदपि किमपि पदं प्रयोक्तुं शक्यम्, अन्विष्यतां, लभ्यते चेत् तस्य प्रयोगः क्रियताम्। तर्हि प्रामाणिकशब्दः नास्ति वा, कः अर्थः इति यदि पृच्छ्यते, प्रमाणेन निवृत्तः प्रामाणिकः भवति। शुद्धिकौमुदी पुस्तके अस्मिन् वाक्ये लेखनावसरे प्रामाणेन निर्वृत्तः इत्यस्ति, मुद्रणदोषः। प्रमाणेन निर्वृत्तः प्रामाणिकः भवति इति भवेत्। यत् प्रमाणेन, केनचित् प्रमाणेन तत् निर्वृत्तं साधितं भवति, तद्भवति प्रामाणिकम्। प्रमाणेन निर्वृत्तः प्रामाणिकः भवति। वाक्यप्रयोगेपि मध्ये मध्ये उच्यते, प्रामाणिकः प्रयोगः अस्ति वा? हेगडे महोदय सर्वान् पृच्छति, एवं प्रयोगः भवितुमर्हति इति वदति चेत् प्रामाणिकः प्रयोगः अस्ति वा इत्युक्ते प्रमाणपूर्वकं कश्चन तद् साधितवान् अस्ति। प्रमाणेन निर्वृत्तम् अस्ति चेत् तद् प्रामाणिकं भवितुमर्हति। प्रमाणसिद्धः यथार्थानुभवकारणीभूतः इत्यादयः भवन्ति प्रामाणिकशब्दस्य अर्थाः। पूर्वोक्ते वाक्ये तु सः कश्चन प्रामाणिकः पुरुषः इत्यस्मिन् वाक्ये तु निष्कपटः, विश्वासार्हः, रुजित्वोपेतः इत्यादयः अर्थाः विवक्षिताः। सः अतीव सरलः अस्ति, कापट्यं न जानाति, सर्वत्रापि ऋजुव्यवहारं करोति, एवं वक्तुम् इष्टमस्ति। तदर्थं ऋजुः, निष्कपटः इत्यादयः शब्दाः प्रयोक्तव्याः। लोके यः कपटः सः न भवति प्रमाणम्। केषुचित् विषयेषु वयं किं वदामः, किमपि उक्त्वा अनन्तरं राजा प्रमाणम् इति नाटकेषु उच्यते। उचितस्य वाक्यस्य प्रयोगविषये जनार्दनः प्रमाणम् इति वयं वदामः। जनार्दनः अपि चारुदेवशास्त्रिणः प्रमाणम् इति वदति कदाचित्। एवं प्रमाणशब्दस्य प्रयोगः क्रियते। तो कपटः जनः प्रमाणं भवितुं नार्हति। लोके यः कपटः सः न भवति प्रमाणम्। यः निष्कपटः भवति
तमेव प्रमाणत्वेन स्वीकरोति लोकः। निष्कपटः सः अस्ति, सः चेत् प्रमाणम् इति लोकः स्वीकरोति। तस्मात् निष्कपटः प्रामाणिकः भवति। यः निष्कपटः अस्ति सः प्रामाणिकः भवितुमर्हति। एवं प्रामाणिकपदस्य परम्परया निष्कपटः इत्यपि अर्थः इति वक्तुं शक्यम्। किञ्चित् कष्टेन साधनीयम् एतत्। यद्यपि प्रामाणिकः इति शब्दस्य प्रयोगः क्रियते, तस्य निष्कपटः इति अर्थः साधयितुं शक्यते। परम्परया सः अर्थः अस्ति इति यद्यपि साधयितुं शक्यं, तथापि प्रामाणिकपदं निष्कपटार्थमात्रमेव बोधयति इति न। प्रामाणिकशब्दस्य निष्कपटः इति एकः अर्थः इति न। तस्मात् कारणात् निष्कपटार्थे प्रामाणिकपदस्य प्रयोगः मा भवतु इति उच्यते अस्माभिः। तर्हि तस्मिन् अर्थे तु निष्कपटः, ऋजुः इत्यादीनां शब्दानां प्रयोगः एव श्रेयसे इति ग्रन्थकारस्य आशयः। अग्रिमं वाक्यमस्ति शुद्धिकौमुदी पुस्तके 84तमं पृष्ठम्। प्रान्तीयभाषाः सर्वाः संस्कृतेनैव पोषिताः। वयं वदामः अस्माकं प्रान्तः भिन्नः। कर्णाटकप्रान्तः अस्ति, महाराष्ट्रप्रान्तः अस्ति, उत्तरप्रदेशप्रान्तः अस्ति। तस्मिन् प्रान्ते काचित् भाषा भवति, सा च भाषा प्रान्तीयभाषा इति कथ्यते। प्रान्तीयभाषाः सर्वाः अपि संस्कृतेनैव पोषिताः इति वाक्यप्रयोगः कृतः अस्ति। तो ग्रन्थकारः वदति अस्मिन् अर्थे प्रादेशिकाः भाषाः, प्रादेशिक्यः भाषाः, समासः कृतः अस्ति प्रादेशिकभाषाः इति प्रयोगः औचित्यम् आवहति। किमर्थं? प्रान्तशब्दस्य कः अर्थः? प्रान्तशब्दः अस्ति संस्कृते। प्रकृष्टः अन्तः प्रान्तः इति उच्यते। अतः प्रान्तः नाम सीमा इत्यर्थः। राज्यमस्ति, राज्यस्य प्रकृष्टः अन्तः नाम अन्तिमः भागः, सः उच्यते प्रान्तः इत्युच्यते। तस्मात् प्रान्तीयभाषा नाम राज्यस्य सीमाप्रदेशेषु या भाषा भवेत् सा इत्यर्थः सिद्धः भवति। प्रान्तीयभाषा इति उच्यते चेत् राज्यस्य यः सीमाप्रदेशः अस्ति तत्र या भाषा उच्यते सा इति अर्थः सिद्धः भवति। स च अर्थः अत्र न विवक्षितः। विशाले प्रदेशे नाम राज्ये याः भवन्ति ताः इत्यर्थः विवक्षितः अत्र। समग्रे अस्माकम् उत्तरप्रदेशे इति यः वक्तुमिच्छति आमूलाग्रं सर्वत्रापि समग्रे राज्ये इति सः वक्तुमिच्छति, किन्तु सः प्रान्ते इति वदति चेत् तस्य राज्यस्य सीमाभागे इति अर्थः सिद्धः भवति। तस्मात् कारणात् प्रादेशिकभाषा इति शब्दप्रयोगः वरम्। चारुदेवशास्त्रिणः अपि स्वस्य वाग्व्यवहारादर्शग्रन्थे एतमेव आशयम् असकृत् प्रकटितवन्तः दृश्यन्ते। तो बहोः कालात् सर्वत्रापि राज्यम् इत्यर्थे प्रान्तशब्दस्य प्रयोगः क्रियमाणः अस्ति।
कर्णाटकप्रान्ते, महाराष्ट्रप्रान्ते, केरलप्रान्ते, वङ्गप्रान्ते इत्यादि प्रयोगः क्रियमाणः अस्ति। कुत्रापि प्राचीनः प्रयोगः दृश्यते वा, प्रामाणिकः प्रयोगः दृश्यते वा इति संशोधनविषयः कश्चन अस्ति, अपेक्षापि अस्ति। तस्मिन् अर्थे प्रान्तशब्दस्य प्रयोगः एव न करणीयः इति कथनं तु समीचीनं, किन्तु कुत्रापि तादृशः प्रयोगः अस्ति वा इति सर्वैरपि अस्माभिः अन्वेषणं कर्तव्यं। यदि अस्ति महत् सौविध्यं सिद्धं भवति, अन्यथा तु ग्रन्थकारस्य आशयानुसारं तत्रापि राज्यम् इति शब्दस्य एव प्रयोगः करणीयः भविष्यति। चिन्तयामः अग्रे। अग्रिमं वाक्यमस्ति, बालकाः अङ्गणे क्रीडन्ति। अङ्गणे क्रीडन्ति। अङ्गणे तत्र अङ्गणशब्दः प्रयुक्तः अस्ति। टकारस्य पञ्चमः, टवर्गस्य पञ्चमः वर्णः णकारः यत्र अस्ति तद्रूपं प्रयुक्तमस्ति अङ्गणे। बालकाः अङ्गणे क्रीडन्ति। तदा अस्माकं मनसि प्रश्नः उत्पन्नः भवति, अङ्गणं नकारः कथम् आगतः? किन्तु ग्रन्थकारः लिखति अङ्गणे इति नत्वोपेतं रूपं प्रयोग अनर्हं न। नत्वसहितं रूपमपि प्रयोगार्हमेव। कथम् इति चेत् अङ्गणम् इत्यत्र गत्यर्थकः अगि धातुः, अगिगतौ इति धातुः अस्ति। तस्य अधिकरणे लुट् प्रत्ययः करणाधिकरणयोश्च इति सूत्रेण अगि धातुः लुट् प्रत्ययः अत्र नत्वं न भवति इति केचन वदन्ति। अतः अङ्गनम् अगि धातुः लुट् प्रत्ययः, तत्र यु इत्यस्य अनादेशः, अतः अङ्गनम् इति रूपं सिद्धं भवति इति केचन। किन्तु अत्र तु प्रयोगः कृतः अस्ति अङ्गणम् इति प्रयोगः कृतः अस्ति। किन्तु नत्वोपेतं रूपं सर्वथा असाधु न। अमरकोशस्य सुधा व्याख्याने उच्यते अङ्गणम् इति पाठेतु पृषोदरादिः इति। इदमिदानीं पृषोदरादिगणविषये किञ्चित् उक्तमस्ति। केचन शब्दाः तत्र स्थापिताः सन्ति, भवितुमर्हति। तत्रैव टिप्पण्यां पृषोदरादिगणे तस्य प्रवेशं निराकृतवतां वादं खण्डयित्वा केचन अङ्गणशब्दस्य पृषोदरादिगणे पातनं न इच्छन्ति। केचन स्थापनं ते खण्डयन्ति। खण्डयन्तः ते यं वादं कृतवन्तः तं वादं खण्डयित्वा सुधा व्याख्यानकारः सोदाहरणं पुनः प्रतिपादयति। अतः खण्डयित्वा तेन सोदाहरणं प्रतिपादितं यत् अङ्गणशब्दः पृषोदरादिगणे प्रवेशम् अर्हति एव इति। अतः नत्वोपेतं रूपम् अपि अङ्गणम् इति रूपं साधु एव। आरम्भे नत्वस्य विषयः यदा आरब्धः कुत्रचित् सहजतया नकारः आगतः भवति इत्युक्त्वा तस्य उदाहरणत्वेन अङ्गणशब्दः दर्शितः आसीत्। किमर्थमिति चेत् अन्यत्र सर्वत्र नत्वं भवेत् इत्युक्ते निमित्तं भवेत्। नत्वस्य निमित्तं तु अस्ति रकारः वा ऋकारः वा षकारः वा।
अङ्गणम् इत्यत्र तत् किमपि नास्ति, तथापि नकारः अस्ति, सः सहजः नकारः इत्युक्तमासीत्। अतः इदानीं तु अङ्गणम् इति प्रयोक्तुं शक्यं, प्रामाणिकः प्रयोगः अपि दृश्यते, तस्मात् निस्सङ्कोचम् अङ्गणशब्दस्य प्रयोगं कर्तुं शक्नुमः। अङ्गनशब्दोऽपि अस्ति, अङ्गनवेदी इति कुत्रापि सुभाषिते अस्ति अङ्गनवेदी, अङ्गनशब्दोऽपि अस्ति, अङ्गणशब्दोऽपि अस्ति। अतः अस्माभिः सम्यक् ज्ञातव्यं, द्वयमपि अस्ति, अङ्गनमपि भवितुमर्हति, अङ्गणम् अपि भवितुमर्हति इति ज्ञातव्यम्। अग्रिमं वाक्यमस्ति, अद्य समाजस्य परिस्थितिः शोचनीया अस्ति। वाक्यम् अत्यन्तं योग्यमस्ति, कालसङ्गतम् अस्ति इदं वाक्यम्। अद्य समाजस्य परिस्थितिः शोचनीया अस्ति। अत्र परिस्थितिः इति शब्दः प्रयुक्तः अस्ति। केचन वदन्ति परिस्थितिः इति शब्दः भवितुं नार्हति, तस्य प्रयोगः अनुचितः इति केचन वदन्ति। किन्तु परिस्थितिः इति प्रयोगः समर्थन अर्हः एव। परिस्थितिः इति शब्दस्य साधुत्वं समर्थयितुं शक्यते एव। कथम् इति चेत् अत्र परि इति उपसर्गः, गतिनिवृत्त्यर्थः ष्ठा धातुः। परि उपसर्गः, ष्ठा गतिनिवृत्तौ इति धातुः, परि ष्ठा इति स्थितमस्ति, क्तिन् प्रत्ययः, तस्मात् परिस्थितिः इति रूपं सिद्धम् अभवत्। परि इत्येतस्मिन् उपसर्गे स्थितात् निमित्तात् परस्य ष्ठाधातु संबद्धस्य सकारस्य षत्वं स्यात्। सकारस्य षत्वम् उच्यते कुत्रचित् उपसर्गात् सुनोति इति सूत्रेण। सकारस्य षत्वविधायकं सूत्रं तदस्ति। तस्मात् कारणात् परिस्थितिः, तत्र परि इति उपसर्गः, तत्र इति निमित्तं, तदनन्तरं यः सकारः अस्ति तस्य षकारः भवति चेत् परिस्थितिः इति रूपम्। शुद्धं रूपं किं? परिस्थितिः इति केचन वदन्ति। षत्वम् अत्र नित्यम् इत्यतः षत्वरहितं रूपम् असाधु इति केचन अभिप्रयन्ति। वयं तु परिस्थितिः इति वदामः, ते वदन्ति परिस्थितिः इति न वक्तव्यं, परिस्थितिः इति मूर्धन्यषकारोपेतं रूपमेव प्रयोक्तव्यम् इति केचन अभिप्रयन्ति। परि इत्यस्य स्थाक्रियया यदि योगः उच्यते तदा एव एषः षत्वस्य प्रसङ्गः। यदि परिगता स्थितिः इति विवरणम् उक्त्वा परि इत्यस्य गम् धातुना सम्बन्धः उच्यते न तु ष्ठा धातुना, तदा तु षत्वं न भवति। वयमेकम् उपायम् आश्रयामः अत्र। परि इति उपसर्गः सत्यमेव, अनन्तरं ष्ठा धातुः अस्ति सत्यमेव, किन्तु अस्य विग्रहवाक्यं कथम् इति चेत् परिगता स्थितिः परिस्थितिः। अतः उपसर्गस्य मध्ये यः गम् धातुः अस्ति, गम् धातुना सह अन्वयः,
साक्षात् ष्ठा धातुना सह अन्वयः नास्ति। तथा अन्वयः अस्ति चेदेव सकारस्य षकारः वक्तव्यः भवति। अतः परिगता स्थितिः इति विवरणम् उक्त्वा परि इत्यस्य गम् धातुना सम्बन्धः उच्यते, न तु ष्ठा धातुना सह, तदा तु षत्वं न भवति। एवं गम् धातोः प्रश्लेषः क्रियते अत्र। प्रश्लिष्टम् इति गम् धातुः, तस्य प्रश्लेषः क्रियते। तस्मात् कारणात् अत्र षत्वं न इति वयं वदामः। एवं प्रादेः धात्वन्तरे सम्बन्धं कल्पयित्वा षत्वस्य निवारणं भाष्ये एव कृतं दृश्यते। भवान् तु इदानीम् उपायं कृत्वा परिस्थितिः इति शब्दस्य षत्वाभावेपि औचित्यं साधुत्वं सम्पादितवान् भवान्। कः भवते अनुमतिं दत्तवान्? प्रामाणिकः प्रयोगः अस्ति किम् इति प्रश्नः क्रियते चेत् एवं प्रादेः, प्र इत्यादीनाम् इत्यर्थः प्रादेः धात्वन्तरे सम्बन्धं कल्पयित्वा, अन्येन धातुना सह सम्बन्धं कल्पयित्वा षत्वस्य निवारणं भाष्ये एव कृतं दृश्यते, महाभाष्ये एव। निस्सेचकः अभिसावकीयति इत्यादौ उदाहरणानि अपि दर्शितानि सन्ति। यं प्रति क्रियायुक्ताः प्रादयः तं प्रति गत्युपसर्गसंज्ञकाः भवन्ति इति महाभाष्यकारः वदति। यत्क्रियायुक्ताः प्रादयः तं प्रत्येव गत्युपसर्गसंज्ञाः इति दुर्धियः इत्यत्र हल् संधि प्रकरणे। सो हल् संधि प्रकरणे एवं विस्तरेण किञ्चित् उक्तमस्ति। व्याकरणे अधिकं ज्ञानमस्ति चेत् तद् परिशीलयितुं शक्यते। ममापि अधिकं ज्ञानं नास्ति, तस्मात् कारणात् यदस्ति तदेव अहं पठितवान् अस्मि। परिस्थितिः इति शब्दः लोके बहुधा श्रूयते इत्यतः भाष्योक्तं क्रमम् अवलम्ब्य स्थितस्य गतिः चिन्तिता अत्र। प्रायः सर्वेषामपि भाषणे परिस्थिति शब्दः श्रूयते एव। वर्तमाना स्थितिः अत्यन्तं भयंकरी अस्ति, क्लेशदायिनी अस्ति, अस्यां परिस्थितौ किं करणीयम् इत्येव न ज्ञायते इत्येवं परिस्थिति शब्दस्य प्रयोगः बहूनां मुखेषु श्रूयते एव। अतः तस्य काचित् गतिः चिन्तनीया। परिस्थितिः इति परिष्कृत्य सर्वत्र कथनं न तथा सुकरं। तस्मात् कारणात् स्थितस्य काचित् गतिः चिन्तनीया। एतादृशी गतिः चिन्तिता व्याकरणशास्त्रे एव। महाभाष्ये एव तस्य उदाहरणं दर्शितम् अस्ति। तस्मात् कारणात् परिस्थितिः इति प्रयोगः न दोषाय इति वयं गृह्णीमः। अन्तिमम् एकं वाक्यं। फाल्गुणमासे महाशिवरात्रिपर्व भवति। फाल्गुणमासे, फाल्गुण मासे इति अपशब्दः। फाल्गुण टकारस्य पंचमवर्गः नकारः अस्ति, तदुपेतं रूपं फाल्गुणमासे एवं प्रयोगः दुष्यति। फाल्गुणमासे तवर्गस्य पंचमः वर्णः नकारः, फाल्गुणमासे इति प्रयोक्तव्यम्। फाल्गुणः इत्यत्र निष्पत्त्यर्थकः फलधातुः, फलनिष्पत्तौ इत्येव धातुः। उनन् प्रत्ययः तस्य, पुनः गुक् च, गुक् प्रत्ययः अपि भवति। स्वार्थे अण्,
नत्वं प्रति रेफशकारौ निमित्तभूतौ निमित्तस्यैव अभावात् अत्र नत्वं न भवति। क्वचित् उक्तिः श्रूयते गगने फाल्गुने फेने नत्वमिच्छन्ति बर्बराः। एतादृशम् एकं वाक्यमस्ति। ये बर्बराः सन्ति, बर्बराः नाम के इति चेत् पामराः, नीचाः, व्याकरणशास्त्रं न जानन्ति, तादृशाः पामराः गगने फाल्गुने फेने अपि नत्वमिच्छन्ति। तेषां भाषणे गगणे इति ते वदन्ति, तथैव फाल्गुणे इति वदन्ति, फेणे इति वदन्ति। तत्र सर्वत्रापि नत्वम् इच्छन्ति, किन्तु ते के इति चेत् पामराः अथवा बर्बराः। तस्मात् कारणात् वयं तु बर्बराः न स्मः। अस्माभिस्तु फाल्गुनः मासः इति नत्वरहितं रूपमेव प्रयोक्तव्यम्। तस्मात् फाल्गुनः इत्यत्र न नत्वम्। अस्माभिः फाल्गुनमासः तथैव गगनं फेनम् इत्यादि नत्वरहितं रूपमेव प्रयोक्तव्यम्। नमो नमः।